ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं भाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ
मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारीं जगन्नाथं
त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं
मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं
मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्। ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं
मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं
मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम् ॐ मल्लारिं जगन्नाथं त्रिपुरारिं जगद्गुरुं मणिविघ्नं म्हाळसाकान्तं वन्देऽहं कुलदैवतम्